सर्वेभ्यो नमः। विदन्त्येव विपश्चिदपश्चिमाः विज्ञावा यत् संस्कृतभाषा यावती पुरातनी चिरन्तनी सनातनी वर्तते तावत्येव आधुनिकी तावत्येव नूतना चापि इयं वर्तते। एतस्याः भाषायाः विशालः यः साहित्यभाण्डागारः वर्तते तत्र प्राचीनं वाङ्मयं विपुलं वरीवर्ति इति तु न संशीतिः, किन्तु समकालिकं साहित्यमपि संस्कृते तावदेव विपुलं वर्तते। तावानेव विपुलः सम्भारः आधुनिकस्य साहित्यस्य संस्कृते वर्तते। अष्टाविंश अष्टादशशतके ऊनविंशतमे शतके वा विंशतितमे शतके एकविंशतितमे शतके एतस्य एकविंशतितमस्य शतकस्य चतुर्थांशे आद्ये यावत् विपुलं साहित्यं संस्कृते विरचितं वरीवर्ति तावत् विपुलं साहित्यं कदाचित् आवेदिककालात् सप्तदशशतकं यावत् न विरचितं स्यात्। वस्तुतः अत्यन्तमेव समृद्धः युगः नवोन्मेषकालो वा वर्तते समकालिक संस्कृत साहित्य सर्जनायाः अयम्। तत्र नवीनाः शास्त्रग्रन्थाः विरच्यन्ते, गम्भीरं मौलिकं चिन्तनात्मकं साहित्यमपि विरच्यते, काव्यसाहित्यमपि नित्यनवीनं प्रकाशमायाति। प्रतिमासं शतप्रायाणि पुस्तकानि मौलिक साहित्य रचनायाः संस्कृते प्रकाश्यन्ते। मयापि प्रतिमासं किञ्चित् एकं वा द्वे वा एकं पुस्तकं वा द्वे वा पुस्तके त्रीणि पुस्तकानि वा उपलभ्यन्ते नवीन संस्कृत साहित्यस्य। मदीये हस्ते राराजते सद्यः प्रकाशितं पुस्तकत्रयं समकालिक संस्कृत साहित्य सर्जनायाः नवोन्मेषं चरितार्थयत्। एतत् पुस्तकत्रयं वर्तते। प्रथमं पुस्तकं तावत् वर्तते कवादर्शने इति शतककाव्यं वर्तते। मुक्तककाव्यं वा वर्तते। प्रणेता चास्य पुस्तकस्य प्रणेता चास्य काव्यस्य वा वर्तते डॉक्टर फीरोजः। डॉक्टर पदवीभाग अयं कविर्वर्तते। सर्वेपि ये संस्कृते कवयन्ति प्रायस्ते डॉक्टर विरुद्ध भाजो भवन्ति, विद्वत् कवयस्ते भवन्ति। क्वचित् क्वचित् अन्यासु भाषासु सर्वथा उच्चोपाधि विभूषिताः प्राप्तोच्च शिक्षाः वा कवयो न भवन्ति। अस्यां परंपरायां तो ये प्राध्यापकाः संस्कृत महाविद्यालयेषु विश्वविद्यालयेषु वा संस्कृतस्य भवन्ति ते एव प्रायः कवयन्ति। अयं कश्चन विशेषो वा स्यात्, किञ्चित् दौर्बल्यम् अपि वा स्यात्। सर्वे नैव कवयन्ति सामान्याः जनाः संस्कृते इति तु सत्यम्। एतत् विद्वत् काव्यं भवति। यत्किमपि संस्कृते प्रणीयते प्रायशः तत् विद्वत् कवीनां रचना सा भवति। अयं डॉक्टर फीरोजः विदितचरो वर्तते। विद्यार्थी कालात् अस्य नैपुण्यं गाम्भीर्यं संस्कृतभाषा वैशारदी मया परीक्षिता वर्तते। कविरयं विद्वानयं वा अन्ये द्वे पुस्तके मदीय करयोर्ये राजेते ते उभे अपि डॉक्टर अमृतभोगायता इत्यस्य विदुषः कवेश्च विरचिते वर्तेते। प्रथमं पुस्तकं वर्तते अन्योक्तिकाव्यामृतं, तस्यापि द्वितीयो भागः अयं वर्तते। प्रथमो भागः पूर्वं प्रकाशितः स्यात्, अयं द्वितीयो भागः प्रकाशितः वर्तते।
एकत्रिंशत् सिद्धिविनायक होम्स भोपाल अहमदाबाद अहमदाबाद इति प्रकाशनगृहात् एतत् प्रकाशितं वर्तते। प्रकाशकः कविः स्वयमेव वर्तते, डॉक्टर अमृतलाल भोगायता। अयमपि डॉक्टर विरुद्धभाग वर्तते। एतस्य गृहसङ्केतः अत्र दत्तो वर्तते। 31 सिद्धिविनायक होम्स भोपाल अहमदाबाद इति वर्तते। 59,100 रूप्यकाणि मूल्यं 59,100 पृष्ठाः पुस्तके वर्तन्ते। 50,100 सार्धशतं रूप्यकाणि वा मूल्यं वर्तते। पुस्तकं मनोहारी वर्तते। काव्यरचना साधीयसी वर्तते। अमृतलाल पंडित कवेः अमृतलाल भोगायतस्य अयमपि पंडित कविर्वर्तते। विद्वत् कवयः केवल कवयस्तु केवलं कपयः कुलजायासा जाया इति प्राचीना उक्तिर्वर्तते। प्रायशः संस्कृते विद्वत् कवयः इदानीं विजृम्भन्ते। एतस्य विषये न अन्यत् किमपि वच्मि, किन्तु अमृतलाल भोगायता महोदयोऽयम् 68 ऊनविंशतमे वर्षे लब्धजनिः। गुर्जर प्रदेश वास्तव्यः, साहित्याचार्यः, पुराणाचार्यः, शिक्षाशास्त्री च वर्तते। तथैव व्याकरणाचार्योऽपि वर्तते। एमफिल पीएचडी इत्यादिभिर्नानोपाधिभिर्विभूषितोऽयं वर्तते। अध्यापनकार्यम् अनेन नैकवर्षाणि यावत् विहितम्। श्रीनारायण संस्कृत विद्यालये, श्री भाविन संस्कृत महाविद्यालये, कर्णावत्याम्, अहमदाबादे इति मन्ये। निर्माण हायर सेकेंडरी विद्यालये कर्णावत्यामेव। अनन्तरं च सोमनाथ संस्कृत विश्वविद्यालये पुराणसंकायाध्यक्षः अयम् अभवत्। सहायकाचार्य पदमपि समलङ्कुरुते स्म। सम्प्रति श्री ब्रह्मर्षि संस्कृत महाविद्यालये प्रधानाचार्य पदे कार्यं कुरुते श्रीमान् डॉक्टर अमृतलाल भोगायता वर्यः। नैके ग्रन्थाः अस्य प्रकाशिताः, नैकानि शोधपत्राणि एतस्य वर्तन्ते। एकलव्य पुरस्कारः, श्रेष्ठ शिक्षक पुरस्कारः, श्रेष्ठ कवि सम्मानः, संस्कृत सेवा सम्मानः, श्रेष्ठ प्रधानाचार्य सम्मानः, संस्कृत पंडित सम्मानः, श्रेष्ठ पुस्तक पुरस्कारः, गुजरात साहित्य अकादमीतः सारस्वत सम्मानः, दिल्ली अकादमी कवि सम्मेलने श्रेष्ठ प्रस्तुतिः इति अस्य नानोपलब्धयो भवन्ति। एतस्य कवेः अधिकं किम् उच्येत। नैके ग्रन्थाः, नैकानि काव्यानि पूर्वमेतस्य प्रकाशितानि सन्ति। अन्योक्ति काव्यामृतम् एतत् यद् वर्तते, तत्रापि 1,100 पद्यानि सन्ति। शतकमिदं वर्तते। अन्योक्ति विधा संस्कृत साहित्ये कापि अत्यन्तमेव महनीया विधा वर्तते, महनीया काव्यविधा वर्तते। अन्यासु भाषास्वपि अन्योक्तयः विरच्यन्ते, किन्तु तादृशी समृद्धिः, तादृशं वैविध्यं, वैपुल्यं च अन्योक्तीनां क्वचित् अन्यासु भाषासु न स्यात्। बिहारी कवेः अन्योक्तयः सन्ति, किन्तु संस्कृते तु अन्योक्तिशतकानि बहूनि सन्ति। भल्लटशतकं समग्रम् अन्योक्तिमयं वर्तते। प्रायशः सर्वैरपि महाकविभिः अन्योक्तीनां प्रणयनं निर्माणं वा विहितम्। पंडितराज जगन्नाथस्य किम् उच्येत। स तु अद्भुतः कविर्वर्तते। अन्योक्तीनां निर्माणे तस्य अनितर साधारणी नैपुणी वर्तते। अन्योक्ति काव्यस्य अप्रस्तुत प्रशंसा काव्यस्य वा अयं विशेषः वर्तते यद् वर्णनं तु अप्रस्तुतस्य क्रियते, किन्तु प्रस्तुतस्य यथा संकेतः मार्मिकतया भवति, हृदय मर्म भिद्यति, यथा संकेतः विधीयते प्रस्तुतस्य अप्रस्तुत वर्णनद्वारेण, तेन समकालिकतापि रक्ष्यते, अलौकिकतापि काव्यस्य रक्ष्यते। तेन प्रस्तुतयोः एतादृशं संगुम्फनं भवति अन्योक्ति काव्ये।
उभयोरपि यद् प्रस्तुतप्रशंसायामपि क्वचित् क्वचित् ध्वनिकाव्यस्य उत्तमकाव्यस्य वा तुल्यता जायते इति आनन्दवर्धनोऽपि महान् ध्वनिपक्षपाती यः भवति सोऽपि निगदति। एतादृशम् अन्योक्तिकाव्यं संस्कृते विपुलं विरचितं। राजेन्द्रमिश्रेण तु संस्कृतसाहित्ये अन्योक्तिपरम्परा इति विषयम् अवलम्ब्य शोधग्रन्थः एव महाकायः शोधग्रन्थः तस्य प्रकाशितः वर्तते। तत्र तत् ग्रन्थं पठित्वा अन्योक्ति वैशिष्ट्यं ज्ञातुं शक्यते। संस्कृते यद् अन्योक्तिसाहित्यं वर्तते तस्य अनेन कविना अन्योक्तिकाव्यनैपुण्यं प्रकटीकृतं। प्रायशः ग्रन्थारम्भे अस्य 15 पूर्वप्रकाशितग्रन्थानां सूची दत्ता। तत्र व्याकरणविषयको ग्रन्थो वर्तते अभिनवं वैराग्यशतकम्, अभिनवशृङ्गारशतकम्, अभिनवनीतिशतकम् इति त्रीणि शतककाव्यानि अस्य पूर्वं प्रकाशितानि। स्तोत्रकाव्यानि अस्य बहूनि प्रकाशितानि। प्रशस्तिकाव्यानि अमृतकाव्यामृतम् इति काव्यसङ्कलनम् एतस्य प्रकाशितम्। शिशुपालवधस्य सन्देहविशोषधि सर्वङ्कया विवेचनात्मकम् अध्ययनम् इति कश्चन शोधग्रन्थोऽप्यस्य प्रकाशितः। एवं नाना शिक्षाग्रन्थाः तस्य प्रकाशिताः सन्ति। अन्योक्ति काव्यामृतम् इति पुस्तकस्य द्वितीये भागे गुरवः स्तुताः नवीनोद्भावना पुरस्सरम् अन्योक्ति रचना अमृतलाल भोगायत पंडितेन कविना वा विहिता। दार्ढ्यं वटानां शिथिलीकरोति पदा पादाहतिर्यस्य मदान्धबुद्धे दीपस्य तस्यैव धुरन्धरस्य तले पदानां सुखमेति जन्तुः इति अयं कविः अत्र अभिप्रैति यत् यस्य मदोन्मत्तस्य गजस्य चरणाघातः महतामपि बद्धमूलानां वटवृक्षाणां मूलोन्मूलनं कर्तुं प्रभवति। दार्ढ्यं वटानां शिथिलीकरोति पादाहतिर्यस्य मदान्धबुद्धेः तादृशा हस्तिनः चरणतले पिपीलिकादयः लघुजन्तवः सुरक्षिताः भवन्ति। दीपस्य तस्यैव धुरन्धरस्य तले पदानां सुखमेति जन्तुः। अत्र व्यङ्ग्यं वर्तते, बहुव्यङ्ग्यं वर्तते। कश्चन महान् शक्तिशाली पुरुषः ये मदान्धाः अन्ये सन्ति तांस्तु विरुणद्धि किन्तु दुर्बलानां रक्षां करोति, दुर्बलान् रक्षति। अथवा ये अत्यन्तं लघवो भवन्ति ते स्वस्य लाघवेनैव स्वतः रक्षन्ते। मदान्धो द्विपः। अत्र द्विप इति संज्ञार्थे द्वीपशब्दस्य प्रयोगः कविना विहितः। अयं व्याकरणपण्डितः वर्तते, अतएव न किमपि वच्मि। तस्य द्विपस्य वा गजस्य वा पादाथः पिपीलिका सुखं जीवति न अवमर्द्यते किन्तु तरवः तेन उत्खात्यन्ते इति अत्र यद्व्यङ्ग्यं वर्तते नाना व्यङ्ग्यार्थ श्रृङ्खला अत्र निर्गच्छति इति वक्तुं शक्यते। कण्टकः पादलग्नोऽपि पीडयत्येव केवलं खण्डितः पुनरेष स्यात् अखण्डं पीडयेत् ततः। मार्मिकी उक्तिर्वर्तते। कण्टकः यदि पादमूले अन्तर्गतः तर्हि पीडा भवति। खण्डितः कण्टकः तथा पीडां नैव वितनुते। यथा हि त्रुट्यति खण्डितो भवति तर्हि अत्यन्तम् अन्तर्मर्म विन्दानः पीडां तनोति। कण्टकः पादलग्नोऽपि पीडयत्येव केवलं खण्डितः पुनरेष स्यादखण्डं पीडयेत् ततः इति। खण्डितः यथा अखण्डं पीडयति तथा खण्डितः न पीडयति इति तत्र समकालिकी परिस्थितिरपि संकेतिता सूचिता।
प्रस्तुतविधानं तु सम्यक् निर्मितम् अनेन। अन्यद् यत् पुस्तकं वर्तते तस्यैव विद्वत्कवेः डाक्टर् अमृतभोगायता वर्यस्य कर्णकर्णामृतम् इति खण्डकाव्यं वर्तते। अत्रापि शतप्रायाः श्लोकाः सन्ति। उभयोरपि पुस्तकयोः उभयोरपि काव्ययोः अन्वय सान्वय भावार्थानुवाद पुरस्सरं प्रकाशनं जातम्। ये असंस्कृतज्ञाः सन्ति, संस्कृतविदो न भवन्ति, तेऽपि सुखेन पठितुं शक्नुवन्ति। यद्यपि फिरोज वर्येणापि सरल हिंदी भाषार्थः प्रदत्तः श्लोकानाम्, अत्रापि अनुवादोऽपि दत्तः, संस्कृत भावार्थोऽपि दत्तः, आङ्ग्लभाषानुवादः अत्र प्रकाशितः। किन्तु संस्कृतकविषु एतत् दौर्बल्यं भवति। स्वयमेव अनुवादं कुर्वन्ति, हिंदी भाषायाम् आंग्ल भाषायां वा, अनुवाद कलां ते न जानन्ति। यदि शोभनाः अनुवादाः भवेयुः तर्हि अन्यासां भाषाणां ये जागरूकाः साहित्यविदः पाठकाः भवन्ति, तेऽपि संस्कृतसाहित्यस्य अनुवादद्वारेण अध्ययने रुचिशीलाः भवेयुः। यादृशः अनुवादः क्रियते तेन छात्राः लाभान्विताः कामं स्युः। संस्कृतभाषा शिक्षणे ते अवश्यमेव साहाय्यं कुर्युः, किन्तु रसिकानां कृते ते अनुवादाः न भवन्ति। ते साहित्यस्य प्रतिष्ठायै अपि तथा न भवन्ति इति किञ्चित् न्यूनता वर्तते। किन्तु अनुवादकानाम् अभावः वर्तते। संस्कृतात् अन्यासु भारतीयभाषासु अत्यन्तमेव नैपुणी अनुवादद्वारेण ये प्रकटीकुर्युः तादृशाः अनुवादकाः न सन्ति। तद्विषयेऽपि विषयान्तरं नैव करोमि अधिकम् उक्त्वा, किन्तु कर्णचरितमधिकृत्य काव्यमिदं वर्तते। विशिष्य महाभारतीयः एकः एव प्रसङ्गः अत्र उद्घाटितो वर्तते। यत् महाभारतयुद्धात् प्राग् कुन्ती स्वपुत्रं कर्णम् उपगच्छति। एकान्ते तेन संवादं विधत्ते, रहस्यम् उद्घाटयति कर्णस्य पुरतः यत् अहं तव जननी वर्ते। पंच पाण्डवानां ज्येष्ठो भ्रातासि त्वं। पंच नैव सन्ति पाण्डवाः, षट् सन्ति इति ज्ञात्वा इदानीं दुर्योधनपक्षात् युद्धं नैव करणीयम् इति सा अनुरुणद्धि कर्णम्। कर्णस्य चरित्रमधिकृत्य बहूनि काव्यानि भारतीयभाषासु विलसन्ति, नाना नाटकानि सन्ति। मराठी भाषायाम् उपन्यासः वर्तते मृत्युञ्जयः इति, यथा अहं स्मरामि। खण्डकाव्यान्यपि बहूनि सन्ति। तत्र कर्णस्य वेदना समकालिकदृष्ट्या तस्य सम्प्रति यः दलितविमर्शः भवति तद्धियापि कर्णस्य मार्मिकी वेदना परामृष्टा। हिंदी भाषायां रश्मिरथी इति प्रसिद्धं काव्यं वर्तते। रामधारी सिंह दिनकर कवेः राष्ट्रीयकवि असौ प्रथते, राष्ट्रीयकविरिति असौ प्रसिद्धो वर्तते। कर्णकुन्ती संवादमाश्रित्यापि महाकवेः रवीन्द्रनाथ ठाकुरस्य वा कर्णकुन्ती संवाद इति बंगभाषायां कविता वर्तते। सापि नाना भाषासु अनुवादद्वारेण प्राप्यते। सापि अत्यन्तं मार्मिकी कविता वर्तते। खण्डकाव्यं वर्तते, वैपुल्यं वर्तते तस्यां कवितायां। कलेवर दृष्ट्यापि सुदीर्घा कविता वर्तते सापि। अनेन कविना कुन्ती यदा रहस्यमुन्मीलयति तदा कर्णः कथम् आहता भवति, कुन्तीं च सभर्सन पुरस्सरम् आक्षिपति।
क्वचित् मन्युः जागर्ति तदीये चित्ते अनन्तरं च कुन्ती स्वकीयां विवशतां यदा विनिवेदयति मातृवात्सल्यं च प्रकटीकरोति तदा कर्णोऽपि अवशो जायते इति भावसम्मर्दः नानाभावशबलितं काव्यमेतद् वर्तते। अत्र आदौ अमर्षः कर्णस्य ग्लानिः कुन्त्याः लज्जा वा प्रीडा वा कुन्त्याः कर्णस्य दानशीलता औदार्यं तस्य अनन्तरं च तस्य वीरस्य क्रोधः दुर्योधनं प्रति तदीया प्रगाढा मैत्री एतत् सर्वम् अत्र निरूपितम्। विचारमूढस्य वचो निशम्य सावेपमाना जननी जनानां कर्णान्तमाकृष्ट विमुक्तमौर्व्या घोषैर्यथा कंपितमस्तकागौ। मार्मिकी उपमा दत्ता यदा कर्णेन प्रतिक्षिप्ता प्रत्याख्याता कुन्ती यत् कीदृशी जननी त्वं तदा वेपमाना जननी कर्णान्तमाकृष्ट विमुष्टमौर्व्या घोषैर्यथा कश्चन गौः कंपते तथा च कंपे इति अत्र उक्तम्। त्वं राजमातासि ममापि माता यावत् स माता जगतोऽपि माता सेवां विधातुं विधिना विधिर्मे सृष्टो विसृष्टो वदनो यथा स्यात् इति कर्णः पृच्छति। अत्र यमकालङ्कारनिवेशः कविना सचमत्कारं विहितः। सानुप्रासपदावली अपि अत्र स्फुरति। वैदर्भी रीतिः सर्वत्र काव्ये वर्तते। कल्पनायाः चारुता मनोहरति। वेदना काव्ये समग्रेऽपि व्याप्ता। वीररसः अत्र प्रधानम्। क्वचित् रौद्ररसोऽपि विजृम्भते। करुणरसोऽप्यत्र अरुन्तुदं समुन्मिषति। अष्टादशे श्लोके याचना शब्दः प्रयुक्तः। अयं व्याकरणविद् वर्तते। मम विषयो व्याकरणं नास्ति। याचना शब्दः भवति वा न वा इति अहं न जानामि। क्वचित् भवति इति परस्तात् मया ज्ञातं। ममैव भ्रान्तिः स्यात्। याच्या इति भवति इति तु जानामि। स्यात् याचनापि भवति कदाचित्। किन्तु प्रायशः सुकवयः याच्या इति पदं प्रयुञ्जन्ति। किं राजयोगो मम पत्रिकायां ये दुर्लभास्ते सुलभा ममापि देवादिदेवस्त्रिदिवं न यातस्ततः परं त्वं दृशिराजमातः। कर्णः संबोधयति यत् कथं तादृश्याः राजमातुः तादृश्याः देव्याः दर्शनम् अद्य सुदुर्लभं दर्शनं मया प्राप्तम्। देवादिदेवः इन्द्रः कवचं गृहीत्वा गतः स तस्मिन् गतमात्रे एव त्वम् आविर्भूता तस्मै मया दत्तः कवचकुण्डलादिकम् इदानीं त्वम् आविर्भूता किं कुर्यां तव कृते त्वया यत् वस्तु याचनीयं वर्तते तदपि दद्याम् इति दानवीरः अत्र साधु प्रकटीकृतः औदार्यं शौर्यं कर्णस्य साधु चित्रितम्। वृत्तं विवर्ण्याद्य पुरस्त्वया मे दुःखाकृतोऽहं सुखवञ्चितोऽपि गूढं निगूढश्चलितेन्धनेन कस्मात् सवह्निः प्रकटीकृतोऽद्य इति अत्र उपमानं यत् दत्तं कालिदासेनापि ज्वलति चलितेन्धनोऽग्निः इति उपमानं शाकुन्तले प्रायोजि तादृशम् उपमानम् अनेन समीचीनतया अत्र उपात्तम्। माता अहं पूर्वमेव दुःखापन्नोऽस्मि दुःखाकृतोऽहं सुखवञ्चितश्चाहं वर्ते इति कथयति। मम जन्म कथानकं संश्राव्य त्वया मम दुःखं द्विगुणीकृतं वृत्तं विवर्ण्याद्य पुरस्त्वया मे समधिकतरं दुःखं प्रापितः।
यथा वह्निः अग्निः मम हृदि यः निगूढः वर्तते, भस्मना आवृतः यः अंगारः वर्तते, स त्वया अनावृतः विहितः इति कथयति। ज्वलति चलितेन्धनोऽग्निः इति वह्निस्त्वया मम हृदि पुनः सन्दुक्षितः इति कथयति। इति कर्णस्य अन्ततः अतिमहद् यत् चरितं वर्तते तस्य युक्तियुक्तं चित्रणम् अनेन भीतं महाभारतेऽपि तत्र एतादृशमेव चरित्रं तत्र वर्तते। नवीनता तु नास्ति तथा काव्ये, किन्तु वाको वाक्यं यत् कुन्ती कर्णयोः संवादे भवति तस्य निरूपणं संवाद नैपुणी द्वारेण सम्यक् विहितं। कर्णस्य चरित्रस्य यत् वैशिष्ट्यं वर्तते तत् समीचीनतया स्फोरितं। मानवता मानवीय भावानां सम्मर्दः अत्र, परस्पर विरुद्धानां भावानां सम्मर्दोऽपि अत्र, भावसन्धि भावशबलतादि सहितं विहित। अन्ततश्च वात्सल्यधारया कुन्ती स्नपयति कर्णं, कर्णोऽपि तस्य वात्सल्यधारया आत्मानं धन्यं मनुते, किन्तु वञ्चनां नैव कुर्यां दुर्योधनं प्रति इति साग्रहं विनिवेदयति। इति कर्णामृतकाव्यं वर्तते। कवेः गर्वोक्तिरपि वर्तते। यत् कर्णामृतकाव्यमेतत् विदां सुधास्वादसमं मदीयम्। कर्णो यथा गाङ्गजले ततार, वाणी प्रवाहे भविता तथेदम्। इति शुभकामना अस्य सफलीभूयात् इति कामयामहे। दशोत्तरशतं पद्यानि एतस्मिन् काव्ये सन्ति। एतस्य कवेः प्रगुणी भवतु काव्यरचना। क्वचित् नवीनान् विषयान् आदाय कवयः लिखन्तु, गद्ये लिखन्तु। श्लोकरचनां तु सर्वे कुर्वन्ति। सर्वे श्लोकरचना श्लोक विरचन रुजा ग्रस्तः प्रतिभान्ति। सरलं मार्मिकं गद्यं सर्वे न लिखन्ति, किन्तु कल्पनाशीलः अयं कविर्वर्तते। बुभुक्षिता स्यात् भुजगी श्रुतं स्यात् दण्डानिकाले कवलीकरोति। क्षम्या परं सा क्षुधिता कदाचित् परन्तु चिन्त्या मम स्यात् सवित्री। कर्णः अत्यन्तमेव अमर्षभाव संवलितः कथयति यत् काचन बुभुक्षिता भुजगी क्वचित् स्वकीयान् पोतानेव ग्रासीकरोति इति अस्माभिः श्रुतं। सा तु क्षम्या, किन्तु सा तु क्षम्या यतोहि सा बुभुक्षा पीडिता एवं करोति, किन्तु त्वं मम जननी, कीदृशी त्वं जननी इति चिन्त्यम् इति कथयति। एतादृश्यः मार्मिक्यः उक्तयः कर्णस्य अत्र सन्ति। अनन्तरं च कुन्ती कर्णयोः सामनस्यं चित्त सामनस्यमपि भवति। कर्णः स्वकीयचरित्रस्य औदात्यं रक्षति, कुन्ती अपि स्वकीयचरित्रस्य गरिमाणं रक्षति इति मानव गरिम्णः काचन कथा इयं वर्तते इत्येव उक्त्वा अत्रैव अद्यतनं वक्तव्यं संहरामि। एवमेव रसिकाः जिज्ञासवः मम वक्तव्यानि शृण्वन्तु। धारावाहिनी मदीयापि अविरामं प्रचलेत् इति